You're listening to Mind Beats channel. Welcome and enjoy. आप Mind Beats channel सुन रहे हैं। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्ममन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्त्रे ज्वालापरिताय सर्वदिक्षोभणकराय फटब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्ममन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फटब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्ममन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फटब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्ममन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फटब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्ममन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फटब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्ममन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फटब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्ममन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फटब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्ममन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने। परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने। परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने। परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने। परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने। परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने। परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने। परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने। परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने। परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फटब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फटब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फटब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फटब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फटब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फटब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फटब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फटब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय। फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने। परकर्ममन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्ममन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्ममन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्ममन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्ममन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्ममन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्ममन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्ममन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्ममन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो। भगवते महासुदर्शनाय दीप्त्रे ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्रीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय। फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्त्रे ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्त्रे ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्त्रे ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्त्रे ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्त्रे ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्त्रे ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्त्रे ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने। परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने। परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने। परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने। परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने। परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने। परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने। परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने। परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने। परकर्ममन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्त्रे ज्वालापरिताय सर्वदिक्षोभणकराय फटब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्ममन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फटब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्ममन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फटब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्ममन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फटब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्ममन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फटब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्ममन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फटब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्ममन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फटब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्ममन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फटब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्ममन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते। ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्ममन्त्रयन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरिताय सर्वदिक्षोभणकराय फट ब्रह्मणे परञ्ज्योतिषे स्वाहा। Thank you for joining me on this journey of deep relaxation. If you enjoyed this practice, please like, share, and subscribe to Mind Beats for more calming and uplifting content. Don't forget to hit the notification bell to stay updated on our latest releases. Namaste and have a wonderful day or night.